पवित्राः अवशिष्यन्ते। श्वः कर्तयिष्यामः। कार्तिक, अद्य किं विद्यालयः न गन्तव्यः? प्रणामाः पितृपादाः। अहं विद्यालयं गच्छामि। भवन्तः कुत्र आसन्? अहम् एतान् वृक्षान् कर्तयन् आसम्। एतान् वृक्षान् कर्तयित्वा भवतः कृते सुन्दरस्य क्रीडाङ्गणस्य निर्माणं करिष्यामि। पितृपादाः, किम् अभवत्? अस्माकं नगरे तु प्रदूषणं बहु वर्धमानम् अस्ति। न जाने सर्वकारः अस्मिन् विषये चिन्तयन् अस्ति न वा? अस्तु, विद्यालयं गच्छ, ततः साक्षात् आपणं प्रत्यागच्छ। अस्तु पितृपादाः। मानवतायाः परमो धर्मः पर्यावरण संरक्षणं, पर्यावरण संरक्षणं, मानवतायाः परमो धर्मः पर्यावरण संरक्षणं, पर्यावरण संरक्षणं, मानवतायाः परमो धर्मः पर्यावरण संरक्षणं, पर्यावरण संरक्षणं, मानवतायाः परमो धर्मः पर्यावरण संरक्षणं, पर्यावरण संरक्षणं। एतत् पर्यावरण संरक्षणार्थं कीदृशम् अभियानम्? एते स्वयमेव अवकरपदार्थम् इतस्ततः क्षिपन्तः गच्छन्ति। अनन्त संसार समुद्रतार नौकायिदाभ्याम्। महोदय, आगन्तुं शक्नोमि? कार्तिक, किमर्थं विलम्बः सञ्जातः? महोदय, आगमनसमये मार्गे महान् सम्मर्दः आसीत्। पर्यावरण संरक्षणं मानवतायाः परमो धर्मः इति उद्घोषयन् जनसमूहः नगरभ्रमणं कुर्वन् आसीत्। अस्तु, उपविश। अद्य वयमपि पर्यावरण संरक्षण विषये एव पठामः। भो छात्राः, सर्वे जानन्ति यत् अधुना प्रदूषणस्य महती समस्या वर्तते। आम् महोदय, मम पितृपादाः अपि वदन्ति यत् अस्माकं नगरे बहु प्रदूषणम् अस्ति। सत्यं, जल, वायु, पृथ्वी सर्वं दूषितं विद्यते। आचार्य, एतस्य प्रदूषणस्य कारणं किम्? साधु पृष्ठं वरुण। वस्तुतः पर्यावरण दूषणस्य कारणम् अस्माकम् आचरणमेव। यथा वयं स्वार्थपूर्त्यर्थं द्रुतगत्या वृक्षान् कर्तयन्तः स्मः, अनावश्यकः प्लास्टिक् प्रयोगः, मोटर् वाहनानां प्रयोगश्च कुर्मः। जलस्य अपव्ययं प्रतिदिनम् अस्माभिः सहजतया विधीयते। सर्वं च दूषितम् अवकरपदार्थं नद्यादि प्राकृतिकजलस्रोतः सुविकीर्यते। यद्येवमेव अस्माकं विपरीतम् आचरणं स्थास्यति तर्हि निश्चयेन एषा सस्यश्यामलाधरा जीवरहिता भविष्यति। अस्तु, श्वः भवन्तः सर्वे पर्यावरण संरक्षणोपरि एकं निबन्धं विलिख्य आगच्छन्तु। आम् गुरवः। वरुण, अत्र किम् अभवत्? भो भ्रातरः, कथमेतत् सुन्दरं क्रीडाङ्गणं दूषितम् अभवत्? मित्र, किं भवता न ज्ञायते? अत्र पर्यावरण संरक्षणार्थम् एकं बृहत् विचारात्मकं सम्मेलनं सञ्जातम्। एषः तस्यैव निष्कर्षः। अहो, एतत् कीदृशं विचारात्मकं सम्मेलनं, येन सुन्दरं क्रीडाङ्गणमेव दूषितम् अभवत्। मित्राणि, शीघ्रं कुर्वन्तु। एतत् सर्वं समीपवर्तिन्यां लघुनद्यां क्षिप्त्वा शुद्धजलेन स्नानं करिष्यामः। जलस्रोतांसि दूषितं कुर्वाणाः स्वच्छजलस्नानम् अभिलषन्ति। कार्तिक, वृक्षा बाधते। आगच्छतु मित्र, अस्माकम् एवापणम्। न, विलम्बः सञ्जातः, अहं गच्छामि। अस्तु। भ्रातः, मह्यमपि एकः प्लास्टिक् स्यूतः दीयताम्। एकं, द्वौ वा? द्वौ एव ददातु। अहो, प्लास्टिकस्य अनौचित्यम् उपदेशशीलानां गुरूणामपि अनावश्यक प्लास्टिक् सङ्ग्रहः।
कार्तिक यावत् जलम् आवश्यकं तावत् पूरयित्वा अन्तः संस्थापितम् इदानीम् अधिकं जलम् आगच्छति तावत् तेन बैक् प्रक्षालनम् एव भवतु अस्तु शीघ्रम् आगच्छतु तर्हि प्रक्षालयामः कार्तिक साम्प्रतं जलस्य न्यूनता वर्धमाना वर्तते न जाने श्वः जलम् आगमिष्यति न वा न आगच्छति जलसमस्याम् अवगच्छन्तः अपि किमर्थं जलस्य अपव्ययं कुर्वन्ति? अद्य गृहकार्ये किं वा लिखामि? आदिनं परितः यदवलोकितं तत्तु पर्यावरणसंरक्षणविरुद्धमेव। एतान् वृक्षान् कर्तयित्वा भवतः कृते सुन्दरस्य क्रीडाङ्गणस्य निर्माणं करिष्यामि मानवतायाः परमो धर्मः पर्यावरण संरक्षणं पर्यावरण संरक्षणम् एतत् सर्वं समीपवर्तिन्यां लघुनद्यां क्षिप्त्वा शुद्धजलेन स्नानं करिष्यामः भ्रातः मह्यमपि एकः प्लास्टिक् स्यूतः दीयताम्। भो छात्राः, पर्यावरण संरक्षणार्थं यत् निबन्धं लेखनीयम् आसीत् तत् लिखितं न वा? आं गुरवः। वरुण, भवता किं लिखितम्? आचार्य, अस्माभिः जल वायु पृथ्वी आकाश इत्यादि प्राकृतिकतत्त्वानां संरक्षणार्थं वृक्षारोपणस्य स्वच्छतायाश्च अभियानम् आयोजनीयं तथा च अनावश्यकः प्लास्टिक् प्रयोगः वाहनप्रयोगश्च परिहरणीयम्। साधु साधु वरुण, अधुना कार्तिक भवान् श्रावयतु। आचार्य, यत् वरुणेन उक्तं तत् सर्वे जानन्ति, परं तथापि पर्यावरणदूषणं निरन्तरं वर्धते। एवं भवतः कोऽभिप्रायः? आचार्य, पर्यावरणं प्रति अस्माकम् एषः कीदृशः व्यवहारः? ये सार्वजनिकतया वृक्षारोपणस्य प्रचारं कुर्वन्ति ते एव तान् कर्तयन्ति। ये अन्येभ्यः प्लास्टिक् प्रयोगार्थम् अवरोधयन्ति ते एव अधिकतया प्लास्टिक् प्रयोगः कुर्वन्ति। ये जलन्यूनता विषये चिन्तिताः ते एव जलस्य अपव्ययं कुर्वन्ति। ये नद्यादीनां स्वच्छतार्थमुपदिशन्ति तेषामेव गृहस्य अवकरपदार्थं नदीषु विक्षिप्यते। यदि वास्तविकरूपेण सर्वे पर्यावरण संरक्षणम् इच्छन्ति तर्हि सर्वादौ परिवर्तनीया अस्माकम् ईदृशी मनोवृत्तिः। मनस्यन्यत् वचस्यन्यत् कर्मण्यन्यत् दुरात्मना मनस्येकं वचस्येकं कर्मण्येकं महात्मना कर्मण्येकं महात्मना।